रास्त्रे सोमनाथं च श्रीशैली मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओङ्कारं ममलेश्वरं। परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुवन्देतु रामेशम् नागेशम् दारुकावने वारणस्यां तु विश्वेशम् त्र्यम्बकम् गौतमी तटे हिमालये तु केदारम् कुश्मेषं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः देन्नरः कृतम् पापं स्मरणेन विनश्यति एतिशाम् दर्शनादेव पातकम् नैव तिष्ठति कर्मक्षयो भवेत् तस्य यस्य तुष्टो महेश्वराः